श्रीरामकवचम् श्रीमदानन्दतीर्थरामायणान्तर्गत ॐ श्रीरामाय तुभ्यं नमः अगस्थिर्वाच आजानुबाहुमरविन्ददलायताक्षाजन्म शुद्धरसहासमुखप्रसादं श्यामं गृहीतशरचापमुदाररूपं रामं सराममभिराम मनुस्मरामि शृणु वक्षाम्यहम् सर्वम् सुत्तीक्ष्णमुनिसत्तम श्रीरामकवचम् पुण्यम् सर्वकामप्रदायकम् अद्वैतानन्दचैतन्यशुद्धसत्त्वैकलक्षणः बहिरन्तः सुतीक्ष्णात्र रामचन्द्रः प्रकाशते तत्त्वविद्यार्थिनो नित्यम् रमन्ते चित्सुखात्मनि इति रामपदेनासौ परब्रह्माभिधीयते जयरामेति यन्नाम कीर्तयन्नाभिवर्णयेत् सर्वपापैर्विनिर्मुक्तो याति विष्णोः परं पदम् श्रीरामेति परं मन्त्रम् तदेव परमं पदम् तदेव तारकम् इति जन्ममृत्योभयापहम् श्रीरामेति वदन् ब्रह्मभावमाप्नोत्य संशयम् ॐ अस्य श्रीरामकवचस्य अगस्त्यर्षिः अनिष्टछन्दः सीतालक्ष्मणोपेतः श्रीरामचन्द्रो देवता श्रीरामचन्द्रप्रसादसिद्ध्यर्थं जपे विनियोगः अथ ध्यानम् प्रवक्ष्यामि सर्वाभीष्टफलप्रदम् नीलजीमूतसङ्काशं विद्युत्वर्णाम्बरावृतम् कोमराङ्गं विशालाक्षं युवानमतिसुन्दरं सीतासौमित्रिसहितं चटामकुटधारिणं शासितूरणधनुर्बाणपाणिं दानवमर्दनं यथा चोरभये राजभये शत्रुभये तथा ध्यात्वा रघुपतिं क्रुद्धं कालानलसमप्रभं क्षीरकृष्णाजनधरम् अस्मद्धूलितविग्रहम् आकरणाकृष्टशरकोदण्डभुजमण्डितम् रणे रिपून् रावणादीन् तीक्ष्णमार्गणवृष्टिभिः संहरन्तं महावीरम् उग्रम् ऐन्द्ररतस्थितम् लक्ष्मणाद्यैर्महावीरैर्हृतम् हनुमदादिभिः सुग्रीवत्यैर्महावीरैः शैलवृक्षकरोद्यतैः वेगात्करालहुङ्कारैः ुक्कारमहारवैः नदद्भिः परिवादद्भिः समरे रावणं प्रति श्रीरामशत्रुसङ्घान् मे हनमर्दय घातय भूतप्रेतपिशाचादीन् श्रीरामशु विनाशय एवं ध्यात्वा जपेत् रामकवचं सिद्धिदायकं श्रुतीक्ष्णवज्रकवचं शृणुवक्ष्याम्यहं शुभं श्रीरामः पातु मे मूर्ध्नि पूर्व चुुवंश है दक्षिण मे रघुवर पश्चिम पापन उतरे मे रघुपति भारम दशरतात्ज भ्रुवोदूर्वादश्या तेम्ये जनार्दन श्रोत्रं मे पाजेन्द्रो दृशो राजीवलोचन घ्राण मे पाजर्षि कंठों मे जानकीपति कर्णमूरेभ्रध्वंसी भारं मे रघुवल्लभः जिह्वां मे वाग्पतिः पातु दन्तवल्लौ रघुत्तमः ओष्टौ श्रीरामचन्द्रो मे मुखं पातु परात्वरः कण्ठं पातु जगद्वन्द्यः स्कन्धौ मे रावणान्तकः धनुर्बाणतरः पातु भुजौ मे वाजिवर्दनः सर्वाण्यङ्गुलिपर्वाणि हस्त मे राक्षत वक्षो मे पा पातु मे हृदय हरि स्थर सीतापति पातु पार्श्वे मे जगदीशर पद्यम मे पा लक्ष्मीशो नभं मे रघुनायक कौसल्येह कटी पा पृष्ठ दुर्गतिनाशन गुहं पा ऋषिकेश सत्यक्रम गुरु शारण कदरा है पातु जानुनी हनुमत प्रिया है जिंग्हे पातु जगत्विया भी में है। पातु में है। पातों में ताटिकांत कहे सर्वांगकम पातु मे विष्णु हो सर्व संधि न है न्यानी इंद्रियानि प्राणादिन पातु में मधुसूत्रना है पातु श्रीराम अपत्रों में सप्तादिन विषयाना भी दिवादिनी भूतानी मक्षम बंधीनी यानि जामतज्ञमहादर्पदळनः पातु तानि मे पूर्वजः पातु वागादीनीन्द्रियाणि च क्रोमाङ्कुराण्यशेषाणि पातु सुग्रीवराज्यतः वाङ्मनो बुद्ध्यहङ्कारैः ज्ञानाज्ञानकृतानि च जन्मान्तरकृतानिह पापानि विविधानि च तानि सर्वाणि दग्वाशु परकोदण्डखण्डनः पातु सर्वतो रामः शार्ङ्गबाणधरा सदा इति श्रीरामचन्द्रस्य कवचम् वज्रसंमितम् गुह्याद्गुह्यतमम् दिव्यम् सुतीक्ष्णमुनिषत्तमः व्यप्पठेत् शृणुयाद्वापि श्रावयेत् वा समाहितः स याति परमं स्थानम् रामचन्द्रप्रसादतः महापातकयुक्तो वा उग्रो वा पठनात् श्रुत्यमाप्नुयात् ब्रह्महत्यादिभिः पापैः नात्र संशयः इति श्रीशतकोटिरामचरितान्तर्गत श्रीमदानन्दरामायणे वाल्मीकीये मनोहरकाण्डे श्रीरामकवचं सम्पूर्णम्